विना व्यं कटेशम् ननाथो न नाथ सदा वयं कटेशम् स्मरामि स्मरामि हरे व्यङ्कटेश प्रसीद प्रसीद प्रियं व्यङ्कटेश प्रयच्छ प्रयच्छ ஸ்ரீமதியே ராமானுஜாய நமக சுப்பிரபாத்தம் துயில் எழுப்புதல் என்ை ராமானுஜமுனி சபா திருமுற்றத்து அடியார்குழாங்களுக்கு சபா சார்பாக அநேக மங்களாசாசனங்களைத் தெரிவித்துக்கொள்கிறோம் ஸ்ரீபட்டர் அருளிச்செய்த கோஷ்டீஸ்தவகராஜகோமலுமலங்குர்வதே पाणितलारविन्दविलसच्चङ्कोत्तम श्रीजुषः यत्केदारकदम्बके परिणदैशाल्यङ्गुरैषाड्बलैर्हंसा कोकनदाशया हरति मे गोष्ठीपुरी मानसम् प्रतिवादिभयङ्करमन्ननरुल्य श्रीयतिराजमङ्गलम् திரமிடோபனிஷத் வியா காரையே கிருபாபலாத் குருகேஷம் தம் யதிராஜாய மங்களம் கருணைக்கு வசப்பட்டவராய் திருவாய்மொழிக்கு உரையிடு வீராக என்று திருக்குறுகை பிரான் பில்லானை நியமித்த யதிராஜருக்கு மங்களம் ஆகுக ஸ்ரீமதே ராமானுஜாய நமக ஆழ்வார் எம்பெருமானார் ஜீயர் திருவடிகளே சரணம் एवम्भूतमत्कैङ्कर्यप्राप्त्युपायतया अवक्लिप्तसमस्तवस्तुविहीनोऽपि अनन्ततद्विरोधि पापाक्रान्तोऽपि अनन्तमदपचारयुक्तोऽपि अनन्तमदीयापचारयुक्तोऽपि अनन्तसह्यापचारयुक्तोऽपि एतत्कार्यकारणभूतानादिविपरीताहङ्कारविमूढात्मस्वभावोऽपि

परभक्ति परज्ञान परमभक्ति विघ्न प्रतिहतोऽपि येन केनापि प्रकारेण द्वयवत्तात्वम् केवलम् <गएवालां> मदीययैव दयया निःशेषविनष्टसहेतुकमच्चरणारविन्दयुगणैकान्तिकात्यन्तिक का। परभक्ति परज्ञान परमभक्ति विघ्नः मत्प्रसादलब्धमच्चरणविन्दयुगळैकाच्यन्तिक मत परभक्ति परज्ञान परमभक्तिः मत्प्रसादादेव साक्षात्कृत यथावस्थित मत्स्वरूप गुणविभूतिलीलोपकरणविस्तारः अपरोक्ष सिद्धमन्येयं स्वभावात्मस्वरूपः मदेकानुभवः मद्दास्यैक प्रियः परिपूर्णानवरत नित्यविशदतमानन्यप्रयोजनानवधिकातिशय प्रिय मदनुभवस्थु तथाविधमदनुभव जनितानवधिकातिशय शेषावस्थोचिता शेष करति रूप नित्य किम् ृतिकाधिदैविक दुःखविघ्नगन्धरहितस्त्वम् द्वयमर्थानुसन्धानेन सह सदैवम् वक्ता यावच्छरीरपातम् अत्रैव श्रीरङ्गे सुभा श्रीमते रामानुजाय नमः पञ्चाङ्गश्रवणं श्रीगोविन्द गोविन्दः गो अस्य श्रीभगवताः महापुरुषस्य श्रीविष्णोराज्ञया प्रवर्तमानस्य आद्यब्रह्मणः द्वितीयपरार्थे श्रीश्वेतवराहकल्पे वैवस्वत मन्वन्तरे तमे कलियुगे प्रथमे भाते जम्बूद्वीपे भारदवर्षे बरदघण्टे मेरोः दक्षिणे पार्श्वे अस्मिन् वर्धमाने व्यवहारिके षष्ट्याः संवत्सराणां मध्ये क्रोतिनाम संवत्सरे दक्षिणायने कृष्णपक्षे वर्षऋतौ कन्यामासे तृतीयां अस्यां सुभदिथौ भृगुवासर युक्तायां रेवतीनक्षत्र युक्तायां श्रीविष्णुयोग श्रीविष्णुकरण सुभयोग सुभकरण एवं गुण विशेषेण विशिष्टायाम् अस्यां सुभदिथौ श्रीभगवदाज्ञया भगवत्कैङ्कर्यरूपम् अद्य करिष्ये श्रीमते रामानुजाय नमः ஆழ்வார் எம்பெருமானார் ஜீயர் திருவடிகளே சரணம்